कन्दाडय स्मृति व्याख्यानमालायाम् अद्य चतुर्थं पञ्चमं व्याख्यानं वर्तते। अद्यतन पुराणम् अस्ति नारदपुराणम्। एनं पुराणमधिकृत्य अस्मान् उद्बोधयितुम् आभासीयपटले समुपस्थिताः वर्तन्ते आचार्य नारायणपूजार् महाशयाः। तेभ्यः संस्कृतपरिषत् पक्षतः सभापक्षतश्च स्वागतं व्याहरामि। एते महाशयाः सुप्रसिद्धा द्वैतवेदान्तपण्डिताः, नैकशास्त्रपारङ्गताः। इदानीं राष्ट्रीय नेशनल संस्कृत राष्ट्रीय संस्कृत विश्वविद्यालये द्वैतविभागाध्यक्ष रूपेण कार्यं कुर्वन्तः सन्ति। एतैः अनेके ग्रन्थाः रचिताः सन्ति। अस्माकं प्रार्थनाम् अङ्गीकृत्य अद्य नारदपुराणमधिकृत्य वक्तुं व्याख्यातुं एते समुपस्थिताः सन्ति। तेभ्यः पुनरेकवारं स्वागतं व्याहरामि। एवमेव अद्यतन सभायाः आध्यक्ष्यं निर्वोढुम् अहम् आचार्य के नीलकण्ठमहोदयान् प्रार्थये। तेभ्यः अहं संस्कृतपरिषत् पक्षतः स्वागतं व्याहरामि। एवमेव अत्र सभायाम् उपस्थितेभ्यः सर्वेभ्यः संस्कृतविद्वद्भ्यः स्वागतं व्याहरामि। व्याख्यानात् पूर्वम् अध्यक्षीयं भाषणं कर्तुम् आचार्यवर्यान् के नीलकण्ठमहोदयान् सविनयं प्रार्थये। हरिः ओम् श्रीगुरुभ्यो नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रं कल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। सर्वेभ्यः नमांसि। अद्य अस्मान् सर्वान् अपि नारद महापुराणस्य औन्नत्यम् उद्दिश्य परिचयं कर्तुम् अत्र उपस्थिताः वर्तन्ते आभासीयपटलद्वारा। तत्र भवन्तः आचार्याः नारायणपूजार् महाशयाः। एते द्वैतवेदान्ते प्रख्याताः विद्वांसः शिष्यप्रियाः शिष्यवत्सलाः एते नारायणपूजार् महाशयाः। प्रथमं तावत् शुभाभिनन्दनानि। किमर्थमिति चेत् अस्माकं आचार्याः पद्मश्रिया विभूषिताः इति श्रुतं शुभावार्ता अस्माभिः ह्यः। भवन्तः सर्वे जानन्ति, वयं प्रतिदिनं शृणुमः। कन्दाडै रामानुजाचार्यवर्याणां स्मृतौ 18 पुराणव्याख्यानमाला इयम् अस्माकं संस्कृतपरिषदः निदेशकवर्यैः महाकविभिः आचार्य पेन्ना मधुसूदन वर्यैः निश्चितम् अस्ति। कदाचित् भवद्भिः दृष्टं स्यात्, ये अत्र विराजन्ते अद्य ते सर्वेपि प्रायः तं महानुभावं पुराणपुरुषं दृष्टवन्तः स्युः। किमर्थमिति चेत् तैः अनेकेषु टीवी माध्यमेन अनेकेषु तैः अनेकानि पुराणानि उद्दिश्य व्याख्यानं कृतम् अस्ति तैः। तादृशानां महानुभावानां शिष्येषु अन्यतमः अस्माकं पेन्ना मधुसूदन वर्यः। एवं मासत्रयात् पूर्वम् एव ब्रह्मश्री कन्दाडै रामानुजाचार्यवर्याः दिवं गतवन्तः। तेषां स्मृतौ इयं व्याख्यानमाला आरचिता अस्ति।
अद्य वयं नारदपुराणस्य औन्नत्यं नारायणपूजार्महाशयानां मुखारविन्दात् शृणुमः। पञ्चमुखी महाशयाः केन्द्रीयसर्वकारस्य पक्षतः पद्मश्री पुरस्कृताः भविष्यन्ति इति अस्माभिः वार्ता श्रुता। तदर्थम् अस्माकं कृते आनन्दाय भवति सा वार्ता। इदानीम् अहं नारायणपूजार महाशयान् सम्प्रार्थये। अस्मान् उद्दिश्य नारदपुराणस्य वैशिष्ट्यं प्रबोधयितुं प्रार्थये। संस्कृत अकाडेमी पक्षतः मत्पक्षतः अपि। महाशयाः आगच्छन्तु, अस्मान् उद्बोधयन्तु। अस्माकं सौभाग्यं यत् भवन्तः अस्माकं प्रार्थनाम् अङ्गीकृतवन्तः इति। आगच्छन्तु, अस्मान् उद्बोधयन्तु। अस्तु, अहं मोबाइल द्वारा पुनः प्रविष्टोऽस्मि। यद्यपि लैपटॉप द्वारा प्रविष्टमासीत् पूर्वं। श्रूयते वा मम ध्वनिः? श्रूयते, श्रूयते, सम्यक् श्रूयते भोः। सम्यक् श्रूयते, सम्यक् श्रूयते, सम्यक् दृश्यते। आदौ तिरुपति क्षेत्रस्थ अधिदेवता भवति श्री वेङ्कटेशः। वेङ्कटेशं प्रणिपत्य मम कुलदेवता भवति लक्ष्मी नरसिंहः। श्रीमल्लक्ष्मी नृसिंहस्य श्रियं दिशतु मे नखः। स्वभक्ताभीष्टदानाय समुपात्त दशाकृतेः। भवति यदनुभावादिडमुकोऽपि वाग्मी जडमतिरपि जन्तुर्जायते प्राज्ञमौलिः। सकलवचनचेतो देवता भारती सा मम वचसि निधत्तां सन्निधिं मानसे च। ब्रह्मश्री कंदाडै रामानुजाचार्य भागानां संस्मरणे 18 पुराणानां परिचय कार्यक्रमः, विशिष्टः कार्यक्रमः संस्कृत परिषद द्वारा समायोजितः इति आदौ प्राक्तन निदेशकान्, अद्यतन कार्यक्रमस्य अध्यक्षवर्यान्, आचार्यान् नीलकण्ठ महाभागान् अहम् अभिवन्द्य, तथैव अधुना निदेशकस्थाने विराजमानान् आचार्य पेन्ना मधुसूदन महाभागान् अपि नमस्कृत्य, तथैव ये केचन अत्र संस्कृतपरिषदः विद्वांसः विलसन्ति सभायां, तान् सर्वानपि अभिवन्द्य, अन्ये ये केचन जिज्ञासवः अत्र सम्प्रविष्टाः सन्ति तान् सर्वानपि अभिनन्द्य, नारद पुराणम् अधिकृत्य किञ्चिदहं प्रस्तौमि। यद्यपि 25,000 श्लोकात्मकः ग्रन्थः भवति इदं नारदीयपुराणम् अथवा नारदपुराणम् अथवा बृहन्नारदीयपुराणं, विभिन्नशब्दैः एतस्य पुराणस्य व्यवहारः भवति। अस्तु, नारदपुराणम् आश्रित्य
किञ्चिदहं प्रस्तौमि। यथा भवन्तः जानन्त्येव, पुराणानि 18 पुराणानि महापुराणानि सन्ति। 18 महापुराणेषु नारदीयपुराणम् अपि एकं भवति। 18 पुराणानां कर्ता सत्यवतीसुतः इति प्रसिद्धम् इदं वचनम्। अन्यानि अपि 18 पुराणेभ्यः अन्यानि अपि पुराणानि बहूनि श्रूयन्ते। तानि उपपुराणानि, औपपुराणानि, उपौपपुराणानि इति पुराणानां मध्ये अनेक भेदाः सन्ति। अनेकविध पुराणानि उपलभ्यन्ते, परन्तु 18 महापुराणानां कर्ता तावत् सत्यवतीसुतः वेदव्यासः। सः साक्षात् भगवान् नारायणः। नारायणः एव व्यासत्वेन अवततार इति स्कन्दपुराणेऽपि प्रमाणम् उपलभ्यते। नारदीयपुराणस्य परिचयः तावत् अस्माकं नारदपुराणे एव उपलभ्यते। नारदपुराणस्य इदं वैशिष्ट्यं भवति, अस्मिन् पुराणे समेषाम् अपि 18 पुराणानां विषयानुक्रमणिका, तेषां पुराणानां गात्रम् अथवा तत्र श्लोकसङ्ख्या, विषयानुक्रमणिका, पुराणानां लक्षणम् इत्यादिकं सर्वमपि अस्मिन्नेव पुराणे उपलभ्यते इत्येतत् नारदपुराणस्य इदं महद्वैशिष्ट्यं भवति। यतोहि अधुना उपलभ्यमानेषु पुराणेषु प्रायः बहुत्र व्यत्यासादिकं दृश्यते। तत्र प्रक्षेपः वा अथवा निष्कासनं वा क्वचित् प्रदूषणं वा, एवं पुराणेषु व्यत्यासादिकं बहुलम् उपलभ्यते। एकैक आवृत्त्यामपि विभिन्नपाठक्रमः दृश्यते। अतः तादृशसन्दर्भे नारदपुराणस्य साहाय्यम् अस्माकम् अत्यन्तम् आवश्यकं भवति। यतोहि नारदपुराणे स्पष्टतया पुराणानां गात्रं किं भवति, पुराणानां प्रतिपाद्यविषयः कः भवति इत्यादिकं स्पष्टतया अत्र निरूपितं भवति। तथैव नारदपुराणस्य पूर्वभागे 97तम अध्याये नारदपुराणस्य विषये उल्लेखः विद्यते। नारदपुराणे एव नारदपुराणं नाम किं, तत्र कति अध्यायाः सन्ति, कति वा श्लोकाः सन्ति, कमुद्दिश्य केन वा इदं पुराणम् उक्तम् इत्यादि रीत्या नारदपुराणस्य विषयसङ्ग्रहः, विषयानुक्रमणिका, तथा तस्य नारदपुराणस्य गात्रम् अथवा तस्य परिमाणं कियद्भवति इत्यादिकम् अत्र स्पष्टतया निरूपितं भवति। तत्र ब्रह्मणा नारदपुराणस्य विषयानुक्रमणिका उपदिश्यते सनकादीन् प्रति। शृणु विप्र प्रवक्ष्यामि पुराणं नारदीयकं 25,000 ब्रह्मकल्पकथाश्रयम्। ब्रह्मकल्पः इत्युक्ते ब्रह्मणः 100 वर्षाणि, स एकः कल्पः इति उच्यते।
चतुर्मुखब्रह्मणः शतं वर्षाणि इत्युक्ते अस्मिन्नेव पुराणे मार्काण्डेय्य ऋषीणां महात्म्यवर्णनसन्दर्भे कालगणना क्रियते। तत्र कालगणनासन्दर्भे एकः ब्रह्मकल्पः नाम कियान् कालः भवति अस्माकं मानुषाणाम् इति सुष्ठु तत्र कालगणना कला काष्ठा निमेष इत्यादि रीत्या क्रमशः निरूपणं नारदीयपुराणे दृश्यते। प्रायः द्वितीय तृतीयाध्याये एव तत् लभ्यते मार्काण्डेय ऋषीणां माहात्म्यवर्णनसन्दर्भे। अस्तु, तर्हि एकस्मिन् ब्रह्मकल्पे प्रवृत्ता या कथा भवति तां कथाम् आश्रित्यैव इदं नारदीयपुराणं भवति। अत्र कति श्लोकाः सन्ति इत्युक्ते 25,000 25,000। तर्हि नारदपुराणस्य परिमाणम् अत्र उक्तं भवति। अनन्तरं प्रश्नः भवति, नारदीयपुराणं केन कं प्रति उपदिष्टम् इति प्रश्नः भवति। तदर्थं द्वितीयः श्लोकः प्रवृत्तः। सूतशौनकसंवादः सृष्टिसंक्षेपवर्णनं नानाधर्मकथाः पुण्याः प्रवृत्ते समुदाहृताः प्राग्भागे प्रथमे पादे सनकेन महात्मना द्वितीये मोक्षधर्माख्ये मोक्षोपाय निरूपणम् इति तत्र सूत शौनकादयः एकत्र सम्मिलिताः आसन्। शौनक ऋषेः आश्रमे अनेके महन्तः ऋषयः सम्मिलिताः तत्र लोकहितचिन्तने ते प्रवृत्ताः आसन्। लोकस्य हितं केन वा भवति इति चर्चां कुर्वन्तः ते संवादं तत्र उपस्थापयन्ति। तदा सर्वेपि शौनकादयः ऋषयः सर्वेपि सूत आश्रमम् आगमिष्यन्ति। तत्र सूतमुनिना व्यासेन साक्षात् उपदिष्टः भवति सूतः। सूतः पौराणिकः इति बहुत्र अस्माभिः पुराणेषु श्रूयते। व्यासशिष्यः भवति सः, साक्षात् व्यासमुखात् उपदेशं प्राप्तवान् इति तस्य महत्त्वं विद्यते। अतः शौनकादयः सर्वेपि ऋषयः स्वजिज्ञासाम् उपस्थापयन्ति सूतस्य पुरतः। तदा सूतः नारदं प्रति सनकादिभिः यदुपदिष्टं तत् उपदिशति। सनकः सनन्दनः इत्यादयः चत्वारः सन्ति, अग्रे आगच्छति तत्। एवं सनकादिभिः चतुर्भिः क्रमशः नारदं प्रति गङ्गातीरे यदुपदिष्टमासीत् तदेव पुराणं भवति नारदपुराणं। नारदाय उपदिष्टं पुराणं नारदपुराणं। तत्र अनेके विषयाः सन्ति। सृष्टिविषयः निरूप्यते, अनेक वर्णाश्रमधर्माणां निरूपणं विद्यते। एवं नारदपुराणस्य पूर्वभागे चत्वारः तत्र पादाः भवन्ति। प्रथमपादः, द्वितीयपादः, तृतीयपादः, चतुर्थपादः इति। प्रथमपादे सृष्टिसंक्षेपवर्णनं, मण्डूकऋषेः वर्णनं भवति। एवं मार्काण्डेय्य मृकण्डु ऋषेः वर्णनं भवति, मार्काण्डेयस्य वर्णनं भवति। तस्मिन्नेव सन्दर्भे गङ्गायाः एवं सगरमहाराजस्य भगीरथस्य तद्वंशस्य सर्वस्यापि विवरणं तत्र प्रथमपादे भवति। द्वितीयपादे तावत् मोक्षधर्माख्यपादः द्वितीयपादः। तत्र मोक्षोपायनिरूपणं भवति।
तदनन्तरं तृतीयपादे वेदाङ्गानां निरूपणं भवति। शिक्षा, कल्प, व्याकरण, छन्दस्सु, निरुक्त, ज्योतिषम् इत्यादि रीत्या यदुच्यते वेदानां षड् अङ्गानि सन्ति, षडङ्गानामपि निरूपणं तत्र भवति। अनन्तरं शुकस्य उत्पत्तिवर्णनं भवति। एतत् सर्वं सनन्देन उक्तं नारदाय महात्मने। सनन्देन नारदं प्रति उपदिष्टम् एतत् सर्वं। तृतीयः पादः भवति महातन्त्रपादः इति। महातन्त्रपादे तावत् बन्धः, मोक्षः, मोक्षसाधनार्थम् अनेकेषां मन्त्राणाम् उपासनं, दीक्षा क्रमः, मंत्रोच्चारण पद्धतिः, एवं अतिथिपूजनम् इत्यादि विषयाः तत्र निरूप्यन्ते। एवं सनत्कुमारमुनिना एतत् अयं तृतीयपादः सनत्कुमारमुनिना उपदिष्टः भवति। अनन्तरं चतुर्थः पादः भवति। तत्र चतुर्थपादे तावत् अनेकेषां धर्माणाम् उपदेशः भवति। दानक्रमः कथं भवति, व्रतादि आचरणं कथं भवति, अनन्तरं कूपखननेन अथवा वापीतडाकादि निर्माणेन, भूदानेन इत्यादि चैत्रादि सकलमासानां निरूपणं प्रायः 65,300 दिनानि एकस्मिन् संवत्सरे भवन्ति। तेषु दिनेषु कर्तव्यकर्मणां निरूपणं सविस्तरं भवति अत्र। एवं तृतीयपादे तत्सर्वं निरूपितं भवति। अन्तिमपादे तावत् सनातनेन नारदाय चतुर्थपादः उपदिष्टः। तत्रापि अनेकेषां तत्र महात्मनां वर्णनं, तैः अनुष्ठितधर्माणां निरूपणम् इत्यादिकं सर्वं तत्र भवति। एवं अयं पूर्वभागः इति। सनकादिभिः चतुर्भिः नारदाय उपदिष्ट तत्त्वानि यानि भवन्ति तेषां संग्रहः भवति नारदपुराणस्य पूर्वभागे। द्वितीयः भागः भवति उत्तरभागः इति। तत्र मान्धातराजानं प्रति वसिष्ठ महर्षिणा उपदिष्ट कथा या भवति सा कथा तत्र निरूपिता भवति। तत्र रुक्माङ्गदः धर्माङ्गदः इति अत्यन्त प्रसिद्धौ द्वौ राजानौ, तयोः कथा तत्र तैः अनुष्ठितस्य एकादशी व्रतस्य माहात्म्यं च तत्र निरूप्यते। तादृश कथायाः वर्णनं भवति उत्तरभागे। अन्ततः गत्वा पुनः तत्र मोहिन्याः सृष्टिः। मोहिनी नाम ब्रह्मणः मानसपुत्री भवति। यतोहि यमस्य प्रार्थनानुसारं चतुर्मुखब्रह्मणा मोहिन्याः नाम या जनानां मनसि सन्देहं वा विपरीतज्ञानं वा अनाचारं वा उत्पादयति तादृशी भवति मोहिनी। तस्याः उत्पत्तिकथनं, तदनन्तरं तस्याः तस्याः कृते शापः दीयते रुक्माङ्गद महाराजस्य राजपुरोहितेन। शापः वसुनामकः सः भवति, तेन शापः दीयते। शापेन विनष्टा सा पुनः ब्रह्मणा वरं प्राप्य पुनः सशरीरं गङ्गादितीर्थयात्रां करोति इति पूर्वभागः उत्तरभागः इति भागद्वयं नारदीयपुराणे भवति। तस्मिन् पूर्वभागे तावत् 4 पादाः सन्ति। 4 पादेषु क्रमशः सृष्ट्यादिनिरूपणं तत्र विद्यते इति अस्माभिः संक्षेपरूपेण इदानीं नारदपुराणस्य परिचयः प्राप्तः। तत्र पूर्वभागे तावत्
अध्यायानां संख्या विभागः एवं भवति। आहत्य 7,200 अध्यायाः भवन्ति। पूर्वभागे तावत् 25,100 अध्यायाः पूर्वभागे 100 अध्यायाः पूर्वभागे भवन्ति। 200 अध्यायाः उत्तरभागे भवन्ति। आहत्य 7,200 अध्यायाः तत्र भवन्ति। नारदपुराणस्य मङ्गलपद्यं किम् अस्ति? अधुना एकैकं क्रमशः वयं पश्यामः। नारदपुराणस्य मङ्गलपद्यं भवति महाभारतस्य मङ्गलपद्यमेव। भवन्तः सर्वेपि जानन्ति महाभारतस्य मङ्गलपद्यं किमिति। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् इति। नारायणं नमस्कृत्य नाम ग्रन्थस्य मङ्गलश्लोके एव स्पष्टं ज्ञायते अस्य ग्रन्थस्य अधिकृतः नाम प्रतिपाद्यः देवः कः इत्युक्ते नारायणः। नारायण एव सर्वथा अस्मिन् पुराणे प्रतिपाद्यते इति स्पष्टं ज्ञायते। नारायणं नमस्कृत्य महाभारते यथा महाभारतस्य कृष्णकथा इति नाम विद्यते तद्वत् नारायणकथा रूपं भवति इदं नारदीयपुराणम् इति। प्रायः महाभारते ये विषयाः निरूपिताः सन्ति तेषां विषयाणां संग्रहरूपेण निरूपणं क्वचित् विस्तरेण निरूपणम् अस्मिन् पुराणे उपलभ्यते इति स्पष्टम् अस्माभिः ज्ञातुं शक्यते मङ्गलपद्य पठनेन। यथा मया पूर्वमुक्तं शौनकाद्याः ये ऋषयः आसन् ते सर्वेपि लोकहितचिन्तने प्रवृत्ताः लोक अनुग्रहकर्तारः वीतरागाः विमत्सराः इति तत्र उच्यते। तादृशः मुनयः सर्वेपि मिलिताः एकत्र ते सभायां मिलिताः आसन्। मिलिताः ते किम् अचिन्तयन् इत्युक्ते धर्म अर्थ काम मोक्षाणाम् उपायान् ज्ञातुमिच्छवः। धर्म अर्थ काम मोक्षाख्य पुरुषार्थ चतुष्टयम् इति उच्यते। एतदेव अपेक्षते सर्वेषां। मोक्षः तावत् सुखम्, सुखरूपं मोक्षः भवति। तर्हि सुखं कस्य नापेक्षते? सर्वेपि सुखम् अभिलषन्ते। सुखाभिलाषिणः सर्वेपि भवन्ति। तर्हि सुखार्थं किम् अपेक्षते इत्युक्ते धर्म अर्थ कामादयः। तर्हि धर्म अर्थ काम एतत् त्रितयेन सम्पाद्यः अन्यः चतुर्थः पुरुषार्थः भवति मोक्षः। तर्हि सुखं सर्वेषाम् अपेक्षते। तादृशसुखप्राप्त्यर्थं के उपायाः सन्ति इति यद्यपि तेषां किमपि नापेक्षते परन्तु ते सर्वेपि लोकहितचिन्तकाः। अत एव ते ऋषयः मुनयः इति उच्यन्ते। तदर्थमेव वीतरागाः विमत्सराः इति उक्तम्। एवं शिष्यप्रशिष्याः सर्वेपि मिलित्वा ते चिन्तने प्रवृत्ताः आसन्। तथा ते तस्य उत्तरं प्राप्तुं सूतमहर्षिम् आगताः। तं प्रति ते पृच्छन्ति कानि क्षेत्राणि पुण्यानि कानि तीर्थानि भूतले कथं वा प्राप्यते मुक्तिः नृणां तापार्तचेतसाम्। एवं तत्र अनेके प्रश्नाः भवन्ति। प्रधानतया अस्मिन् भूमण्डले
विद्यमानानां तीर्थानां क्षेत्राणां परिचयः, तेषां माहात्म्यं, तत्र विशिष्टं तीर्थं किं भवति, विशिष्टं क्षेत्रं किं भवति इति निरूपणाय ते प्रार्थनां कुर्वन्ति। किमर्थम् एतत् सर्वम् इत्युक्ते तीर्थक्षेत्रादि अटनेन, तत्र भक्त्या स्नानादि व्रताचरणेन अस्माकं मनःशुद्धिः भवति। मनःशुद्ध्या तावत्, अंतःकरणशुद्ध्या तावत् भक्तिः उदेति। भक्त्या ज्ञानं, ज्ञानेन भगवत्प्रसादः मोक्षः इति एतदर्थं ते तद्विषये चिन्तयितुं ते प्रवृत्ताः। एवं सूतमहर्षिं यदा ते एतद्विषये अपृच्छन्, तदा सः वदति, शृणुध्वं ऋषयः सर्वे यदिष्टं वो वदामि तत्, गीतं सनकमुख्यैस्तु नारदाय महात्मने। भो ऋषयः, भवतां कृते अहम् उपदिशामि। किम् उपदिशामि इत्युक्ते सनकमुख्यैः, सनक, सनन्दन, सनातन एतैः नारदं प्रति यद् उपदिष्टं तदेव अहम् उपदिशामि। तदुच्यते पुराणं नारदोपाख्यम्। एतदेव नारदपुराणम् इति व्यवह्रियते लोके। पुराणं नारदोपाख्यम् एतद् वेदार्थसंहितम्। वेदे यत् प्रतिपाद्यते, यतोहि इतिहासपुराणाभ्यां वेदं समुपबृंहयेदिति वचनं विद्यते। इतिहासपुराणाभ्यां वेदम्, इतिहासः इत्युक्ते महाभारतं रामायणं च, पुराणानि इत्युक्ते 18 महापुराणानि। एतैः वेदविस्तारः कर्तव्यः, यतोहि वेदार्थः न सुग्राह्यः। सुलभतया वेद अर्थ ज्ञानं न भवति। तदर्थं महर्षिणा व्यासेन, भगवता वेदव्यासेन 18 पुराणानि तथा वेदार्थनिरूपणाय इतिहासः महाभारतं च निरूपितं विद्यते। अतः नारदपुराणे यत् निरूपितं स सर्वोऽपि वेदार्थ एव इति वेदार्थसंहितं। सर्वपापप्रशमनं, दुष्टग्रहनिवारणं, दुःस्वप्ननाशनं, धर्म्यं भुक्तिमुक्तिफलप्रदम् इति एतस्य नारदपुराणस्य श्रवणेन वा पठनेन वा कथनेन वा किं फलं लभ्यते। यतोहि अस्माकं भारतीयदार्शनिकानाम् अथवा शास्त्राणाम् अयं सम्प्रदायः भवति। यः कोऽपि यत्किमपि शास्त्रं पठितुं नेच्छति, यच्च शास्त्रं सप्रयोजनं भवति, यस्य शास्त्रस्य प्रयोजनं विद्यते, यस्मिन् शास्त्रे अपूर्व अर्थः निरूपितः भवति, यस्य शास्त्रस्य सः स्वयं अधिकारी भवितुम् अर्हति, स एव तच्छास्त्रम् अधिकारी सन् प्रयोजनप्राप्तये विशिष्टार्थज्ञानाय सः शास्त्रं प्रविशति अथवा पठति, अध्ययनं करोति। एतदेव उच्यते शास्त्रे अनुबन्धचतुष्टयम् इति। अनुबन्धचतुष्टयम् अस्ति चेदेव विषयः, प्रयोजनम्, अधिकारी, सम्बन्धः। तत्र अपूर्वः कश्चन विषयः प्रतिपादितः स्यात्, तस्य विषयस्य ज्ञानसम्पादने सति प्रयोजनं विशिष्टं किमपि प्राप्यं स्यात्। अपि च तादृशविषयज्ञाने अधिकारी यः भवति स एव पठितुं शक्नोति, अध्येतुं शक्नोति। अपि च तस्य प्रयोजनस्य, विषयस्य, अधिकारिणः एवं एतेषां परस्परं सम्बन्धश्च अपेक्षते।
इंटरलिंक इति उच्यते। एवं अस्य पुराणस्य अनुबन्धचतुष्टययुक्तत्वात् ये केऽपि मुमुक्षवः सन्ति, नाम मोक्षं प्राप्तुम् इच्छन्ति, ते सर्वेऽपि अधिकारिणः। अत्र किं निरूप्यते? मोक्षसाधनानि निरूप्यन्ते। लोके विद्यमानानि भौतिकसाधनानि कानिचित् भवन्ति, अभौतिकसाधनानि कानिचित् भवन्ति। भौतिकसाधनानि नाम तीर्थक्षेत्रादीनाम् अटनं, व्रतादि आचरणम्, उपवासादिकरणम्, एवं कर्मणां निरूपणं भवति। त्रिविधकर्मणां निरूपणं तत्र भवति। एवं कर्मणां निरूपणेन कर्मणा अंतःकरणशुद्धिः भवति। अंतःकरणशुद्ध्या तावत् भगवती भक्तिः जायते, भक्त्या ज्ञानम् इत्यादि रीत्या क्रमशः अत्र निरूपणं दृश्यते। सनकसनन्दादयः, सनकः वदति आदौ नारदाय यदुपदिष्टं सनकेन, किमर्थम् उपदिष्टम्? एवमेव उपदिष्टं वा इत्युक्ते नैव। नारदोऽपि यदा गङ्गातीरे आसीत् तदा तत्र एते चत्वारः सनकादयः आसन्। तान् दृष्ट्वा नारदः चिन्तयति, महात्मनां सङ्गः जातः, कथञ्चित् एतैः किमपि ज्ञानं प्राप्यमेव मया। तदर्थं लोकहितचिन्तकः नारदः तान् पृच्छति, भगवन् लक्षणं वदत हे बुधाः। भगवान् कः? तस्य लक्षणं किम्? यतोहि इदम् अखिलं जगत् येन विनिर्मितम् अस्ति, स्थावर जंगमात्मकं जगत्, अस्य जगतः कारणं किं भवति? सः कः? तस्य लक्षणं किम्? तस्य उपासना कथं कर्तव्या इत्यादि रीत्या नारदः सनकादि मुनीन् पृच्छति। अपि च गङ्गापादोदकं यस्य, अस्य जगतः कारणं यः विद्यते तस्य गंगा स्वयं पादोदकं भवति। तस्य पद्भ्यां समुद्भूता सा गंगा। गंगा पादोदकं यस्य स कथं ज्ञायते हरिः। सः हरिः। किमर्थं सः हरिः इति उच्यते? यस्य पादोदके निमज्जनेन अस्माकं पापानि हरति इति हरिः। अस्माकं पापानि विनाशयति सः, अतः सः हरिः। कथं च त्रिविधं कर्म सफलं जायते नृणां, ज्ञानस्य लक्षणं ब्रूत तपसश्चापि मानदाः, अतिथेः पूजनं वापि येन विष्णु प्रसीदति, एवमादीनि गुह्यानि हरितुष्टिकराणि च इति नारदः पृच्छति। त्रिविधं कर्म, यज्ञयागादिकम्, अध्ययनं, दानादिकम्, एतत् त्रिविधं कर्म भवति। इज्जा अध्ययन दानानि इति अग्रे अस्मिन्नेव पुराणे निरूपितं भवति। तत्सर्वं विस्तरेण वक्तुं न शक्नोमि, अतः संक्षेपेण वदामि। त्रिविधं कर्म कथं कर्तव्यं, तस्य फलं किं भवति, तेन भक्तिः जायते, भक्त्या च ज्ञानं, ज्ञानस्य लक्षणं किं भवति, भगवद्भक्ताः कीदृशाः भवन्ति इत्यादि, अतिथिपूजनं कथं कर्तव्यम् इत्यादि विषयान् अधिकृत्य माम् उपदिश इति नारदः पृच्छति। अत्र पश्यन्तु, शौनकादीनां यः प्रश्नः आसीत् स एव प्रश्नः नारदस्यापि भवति, स एव प्रश्नः शौनकस्यापि भवति। एवं
अस्मिन् पुराणे एकरूपता सर्वत्रापि दृश्यते, कुत्रापि परस्परं विरोधः नास्ति। अतः इदं पुराणम् अत्यन्तं परिशुद्धं प्रमाणभूतं विद्यते इति वक्तुं शक्यते। तत्रैव आदौ नारदकृता विष्णुस्तुतिः विद्यते। अत्यन्तं सुन्दरा सा भवति विष्णुस्तुतिः। तत् यदि शक्यते भवन्तः पश्यन्तु, आरम्भे एव भवति, द्वितीय तृतीय अध्याययोः विष्णुस्तुतिः अत्यन्तं मधुरा भवति सा। एवं नारदकृतप्रश्नस्य सनकः आदौ उपदेशं करोति उत्तररूपेण। तत्र भगवतः 10 अवताराणि यानि सन्ति, विविध अवताराणि, तेषां निरूपणं भवति। अनन्तरं मृकण्डु ऋषेः महात्म्यं, तस्य तपः, तदनन्तरं तस्य पुत्रः जायते मार्काण्डेय इति। मार्काण्डेयस्य स्वमहिमा प्रदर्शनार्थं भगवान् किं करोति, सर्वं विनाशयति, प्रलयदर्शनं कारयति। तस्य प्रलयकाले भगवतः महत्त्वं किं भवति, भगवान् प्रलयकाले कथं तिष्ठति इति दर्शयितुं मार्काण्डेयमुनिं अनुगृह्णाति भगवान् नारायणः। अनुगृह्य सर्वं ब्रह्मांड रूपं यत् जगद् विद्यते तस्य विनाशं कारयित्वा वटपत्रशायी सन् भगवान् तत्र कीटरूपेण मार्काण्डेयमपि उपस्थापयति। तदा तद्दृष्ट्वा मार्काण्डेयः भगवतः महिमानं दृष्ट्वा तस्य प्रार्थनां करोति। तदपि स्तोत्रम् अत्यन्तं सुन्दरं विद्यते। तत्र अनन्तरं भूगोलवर्णनादिकं विद्यते। सत्कर्मणः प्रशंसा भवति। भगवद्भक्तानां स्वभावः कः भवति, भक्तिमार्गः कथं भवति इत्यादिरीत्या निरूपणं तत्र दृश्यते। तदनन्तरं स्पष्टतया एतस्य पुराणस्य तत्र अभिप्रायः कः इति ज्ञातुं शक्यते। भक्त्या सिद्ध्यन्ति कर्माणि कर्मभिस्तुष्यते हरिः, तस्मिन् तुष्टे भवेत् ज्ञानं ज्ञानान् मोक्षम् अवाप्यते। भक्तिस्तु भगवद्भक्त संघेन खलु जायते। नाम भक्त्या सिद्ध्यन्ति कर्माणि। आदौ भक्तिः मूलभूता काचित् अपेक्षते। भक्तिरस्ति चेदेव मन्दिरं गच्छामः, प्रदक्षिणादिकं कुर्मः, नमस्कारं कुर्मः, अथवा विहितकर्मणाम् अनुष्ठानं। नाम किञ्चित् आदौ भक्तिः अपेक्षते। कर्मणाम् अनुष्ठानेन सैव भक्तिः किञ्चित् वर्धते। यदा भक्तिः वृद्धा भवति तदा कर्मणि निष्ठा अधिका भवति, निष्कामकर्म आचरणं भवति। नाम किमपि फलम् अनपेक्ष्य कर्म अनुष्ठानं करोति अधिकारी साधकः। तेन निष्कामकर्मणा भगवान् तुष्यति। भगवान् यदि सन्तुष्टः भवति, भगवतः प्रसादः यदा भवति, तदा ज्ञानम् उपलभ्यते। ज्ञानलाभेन अधिक प्रसादः भगवतः भवति इत्यादि रीत्या तत्र निरूपणम् अस्मिन् प्रसंगे दृश्यते मार्काण्डेय चरितसन्दर्भे। एवं देवैः विविधरीत्या नारायणस्य स्तुतिः कृता भवति। तस्याः स्तुतेः वर्णनं यथा पूर्वं मया उक्तं कालगणना प्रकारः तदपि तत्र विद्यते। विशिष्ट विषयः कश्चन मया अत्र प्रतिपादनीयः। अधुना सान्दर्भिकः अयं विषयः भवति। अधुना प्रयागक्षेत्रे महाकुम्भसम्भ्रमः भवति। अस्माकं संस्कृतपरिषदः निदेशकवर्याः अपि तत्र गताः इति अधुनैव उक्तं तैः। तर्हि प्रयागक्षेत्रमाहात्म्यम् अस्मिन् पुराणे उपलभ्यते। आरम्भः कः इत्युक्ते क्षेत्राणाम् उत्तमं क्षेत्रं तीर्थानां च तथोत्तमम् इति
किं क्षेत्राणाम् उत्तमं क्षेत्रं किं तीर्थम् उत्तमम् इति प्रश्नः प्रथमः प्रश्नः। तस्य प्रथमप्रश्नस्य उत्तरं विद्यते सनकादिभिः दत्तम् उत्तरं। तत्र तीर्थानाम् उत्तमं तीर्थं क्षेत्राणाम् उत्तमं क्षेत्रम् इत्युक्ते गंगा यमुनयोः योगं वदन्ति परमर्षयः। स्पष्टमुक्तं गंगा यमुनयोः योगम्। गंगा यमुनयोः संगमः यत्र भवति, गंगा भवति विष्णुपदसम्भूता, यमुना भवति सूर्यसम्भूता, रविजा इति उच्यते। रविः भवति विष्णुपदाश्रयः, नाम विष्णुपदं नाम आकाशः। आकाशे विद्यमानः रविः, विष्णुपदसम्भूता गंगा भवति। यमुना भवति आकाशे विष्णुपद आश्रित रविसुता यमुना भवति। एवं गंगा यमुनयोः संगमः एका भवति नदी साक्षात् भगवत् सम्बद्ध, अन्या भवति भगवद् भक्त सम्बद्ध। भगवत् सम्बद्ध भगवद् भक्त सम्बद्ध अनेन किं ज्ञायते? भगवती भक्तिः अपेक्षते, भगवद् भक्तेषु अपि भक्तिः अपेक्षते। द्वयोः संगमः भवति चेदेव महत् पावित्र्यम् उपलभ्यते। गंगा यमुनयोः योगं वदन्ति परमर्षयः। सितासितोदकं तीर्थं ब्रह्माद्याः सर्वदेवताः मुनयः मनवश्चैव सेवन्ते पुण्यकाङ्क्षिणः। प्रयाग क्षेत्रस्य महत्त्वं कियद् विद्यते। सितासितोदकं, य गंगायाः जलं भवति अत्यन्तं शुभ्रं भवति, यमुनायाः जलं श्यामवर्णं भवति। अतः सितासितोदकं तीर्थं, द्वयोः मेलनं यत्र जातं तत्तीर्थं के सेवन्ते इत्युक्ते ब्रह्माद्याः सर्वदेवताः। ब्रह्माद्याः देवताः मुनयः मनवः सर्वेपि सेवन्ते पुण्यकाङ्क्षिणः। पुण्यम् अभिलषन्तः ते सर्वेपि तादृशं तीर्थं सेवन्ते। गंगा पुण्यनदी ज्ञेया यतो विष्णुपदोद्भव रविजा यमुना ब्रह्मन् तयोर्योगः शुभावहः। गंगा पुण्यनदी ज्ञेया यतो विष्णुपदोद्भव, विष्णुपदात् सम्भूता इति कृत्वा गंगा अत्यन्तं प्रशस्ता। रविच लोकं प्रकाशयति रविः, सः विष्णुपदे आश्रितः विष्णुभक्तः, तेन सञ्जाता भवति यमुना, तयोर्योगः शुभावहः इति। एवं यानि क्षेत्राणि पुण्यानि समुद्रान्ते महीतले तेषां पुण्यतमं ज्ञेयं प्रयागाख्यं महामुने। प्रयागः इत्युक्ते समस्त भूमण्डले अत्यन्तं पुण्यतमं क्षेत्रं भवति। प्रयाग इति नाम किमर्थम् आगतमस्य इत्युक्ते इयाज वेधा यज्ञेन यत्र देवं रमापतिं तथैव मुनयः सर्वे चक्रुश्च विविधान् मखान्। यत्र वेधा चतुर्मुख ब्रह्मा स्वयं यत्र यागादि कर्माणि अनुष्ठितवान्, न केवलं चतुर्मुख ब्रह्म, सर्वेपि देवाः विविध मखान् नाम यज्ञान् अनुष्ठितवन्तः। अतः तस्य स्थलस्य नाम प्रयाग, प्रकृष्ट याग स्थानम् इति इत्येतस्मिन् अर्थे प्रयाग इति तस्य नाम विद्यते। अतः तस्य स्थानस्य महत्त्वम् अधिकं विद्यते। गंगा यमुनयोर्योगः अधिकः काश्या अपि द्विज। तत्र वदति काशी अत्यन्तं, काशीमरणान् मुक्तिः इति बहुत्र पुराणेषु श्रूयते, परन्तु काश्या अपि
काशी अपेक्षयापि गंगा यमुना यमुनयोः योगः अधिकः यस्य दर्शनमात्रेण नरा यान्ति परां गतिम्। अपि च भवन्तः सर्वेपि चिन्तयन्ति, अरे अधुना तु महाकुंभ महोत्सवः तत्र प्रचलति, अस्माभिः गन्तुं न शक्यते खलु, वयं दुरदृष्टशालिनः इति मनसि खेदः मास्तु। यतोहि मकरस्थे रवौ गंगा जलमात्रव्यवस्थिता। मकरस्थे रवौ, अधुना मकर संक्रांतिः, मकर राशौ इदानीं रविः विद्यते, अतः मकरस्थे रवौ, रविः यदा मकर राशिं प्रविशति तदा गंगा जलमात्रे व्यवस्थिता। यत्र कुत्रापि नदी तटाका यत्र कुत्रापि जलस्थानमस्ति तत्र सर्वत्रापि गंगायाः सान्निध्यं भवति। पुनाति स्नानपानाद्यैः नयति इन्द्रपुरं जगत्। अतः गंगा सर्वत्र अधुना सन्निहिता भवति जलस्थानेषु। अतः यत्र कुत्रापि भवन्तः सूर्य उदयात् प्राक् माघस्नानं कुर्वन्ति चेत् महत् पुण्यं भवद्भिः प्राप्यते, गंगा स्नान पुण्यं भवद्भिः प्राप्यते। अस्तु, तदपि न शक्यते चेत् इदानीं भवद्भिः पुराणकथा श्रूयमाणा अस्ति। अस्मिन्नेव पुराणे उक्तं, पुराणसंहिता वक्ता हरिरित्यभिधीयते। स्वयं श्रीहरिः यः पुराणवक्ता भवति तस्मिन् स्थित्वा पुराणं वाचयति। अतः पुराणवक्ता यदा पुराणं वाचयति, पुराणं वदति, तस्मिन् सन्दर्भे तत्र विशेषतः हरिसान्निध्यं तत्र भवति। अतः तस्मिन् भक्तिं कुर्वतां नृणां गंगास्नानं दिने दिने। प्रतिदिनं भवन्तः पुराणश्रवणं कुर्वन्ति चेत् तादृशपुराणवक्ता यः भवति तस्मिन् भक्तिं कुर्वन्ति चेत् अलं गंगास्नानपुण्यं लभ्यते। एवं पुराणश्रवणे भक्तिः गंगास्नानसमाद्विजा तद्वत्तरि च या भक्तिः सा प्रयागोपमा स्मृता। अतः पुराणे या भक्तिः श्रद्धा भवति सा भवद्भिः क्रियते चेत् गंगास्नानतुल्यं तद्भवति। पुराणवत्तरि या भक्तिः भवति सा प्रयोगोपमा, प्रयागक्षेत्रगमनेन यत् पुण्यं प्राप्यते तत् पुण्यं भवद्भिः प्राप्यते। अतः अस्माभिः तत्र गन्तव्यमासीत्, अस्माकं भागधेयं नास्ति इति चिन्ता मास्तु, पुराणश्रवणेनैव। अतः मया विस्तरेण प्रयागमाहात्म्यम् अत्र निरूपितं विद्यते। यद्यपि अध्यायद्वयेन अध्यायत्रयेण निरूपणं भवति नारदपुराणे, तथापि कतिचन श्लोकाः मया अत्र निरूपिताः सन्ति। अन्ततः गत्वा उत्तरभागम् अहं प्रविशामि। आदौ तीर्थानाम् उत्तमं तीर्थं, क्षेत्राणाम् उत्तमं तथा इति प्रश्नः आरब्धः। तेन तस्य प्रश्नस्य उत्तरं दत्तं सनकमहर्षिणा। तत्र सन्दर्भवशात् गंगायाः महत्त्वं निरूपयन् आदौ गंगा कथं सम्भूता, गंगायाः उद्भवे कारणं किम् इत्यादि कथां निरूपयितुं यदा वामनरूपी भगवान् त्रिविक्रमः सञ्जातः, सः द्वितीयं पादं यदा उपरि स्थापितवान् तदा तस्य पाद अंगुष्ठ आघातेन तत्र जलं स्रवति। सा एव गंगा इति गंगायाः उत्पत्तिम् आदौ निरूपयति। तदनन्तरं भुवि सा गंगा कथमागता इति तत्र सगरमहाराजस्य, तत्र तस्य ये सर्वेपि सहस्राधिकपुत्राः आसन् तेषां कपिलाश्रमे मरणं,
तेषाम् उद्धरणार्थं तस्य पुत्रस्य पौत्रस्य अनन्तरम् अन्ततः गत्वा भगीरथः सः प्रयत्नं कृत्वा गङ्गां भुवि आनयति। तेन सगरपुत्राः सर्वेपि उद्धृताः भवन्ति इति गङ्गायाः माहात्म्यम्। तस्मिन्नेव वंशे अग्रे मित्रसः इति कश्चन राजा आगच्छति। तस्यापि शापवशात् राक्षसत्वम् आगतमासीत्। तत्परिहारार्थमपि गङ्गाजलप्रोक्षणं तत्र भवति। तेन तस्य उद्धारः भवति इति तस्मिन् वंशे ये सर्वेपि आगताः गङ्गायाः आनयने ये परिश्रमं कृतवन्तः तेषां कथानिरूपणं तत्र आदौ भवति पूर्वभागे। तदनुसारम् अग्रे भक्त्यादीनां निरूपणं, दानादीनां, व्रतादीनाम् इत्यादीनां निरूपणं भवति। एतत्तु पूर्वभागे जातम्। इतोपि एकम् एव अंशम् अहं निरूप्य विरमामि। उत्तरभागे तावत् एकादशी महात्म्यवर्णनसन्दर्भे रुक्माङ्गदस्य कथा तत्र निरूप्यते। रुक्माङ्गदः इति कश्चित् राजा, सः एकादशी व्रते अत्यन्तं निष्ठः आसीत्। तस्य राज्ये तावत् यः कोऽपि शिशुर्वा भवतु वृद्धो वा भवतु सर्वोऽपि जनः एकादशी व्रतम् अत्यन्तं निष्ठुरेण पालयन्ति स्म। एतेन किं जातमित्युक्ते एकादशी व्रतमाहात्म्येन भूलोके क्वापि पापि जनः एव नासीत्। यतोहि एकादशी व्रतानुष्ठानेन सर्वेपि पापविमुक्ताः स्वर्गमेव गच्छन्ति स्म। नरके कोऽपि नासीत्। तदा नरके कोऽपि नास्ति चेत् इदानीं देशे कुत्रापि चौर्यादिकम्, अनीति अन्यायादिकम् अथवा देशस्य यः नियमः भवति, कान्स्टिट्यूशन् इति उच्यते खलु, तस्य विरोधः कुत्रापि न भवति चेत् अस्माकं आरक्षकविभागः किमर्थम् अपेक्षते? नैव अपेक्षते। तद्वत् समस्तभूमण्डले सर्वेपि एकादशी व्रतनिष्ठाः पापहीनाः पुण्यशालिनः एव सर्वेपि आसन्। तस्मिन् सन्दर्भे यमलोकं कोऽपि न गच्छति स्म। परन्तु यमस्य कार्यं किं? दण्डनं। दण्डनाय कोऽपि जनः, दण्ड्यः जनः एव नास्ति। अतः यमः बहु दुःखितः आसीत्। तस्मिन् सन्दर्भे कानिचित् वचनानि तेन उक्तानि, तद् अस्माकं मार्गदर्शकं भवति इति दृष्ट्या अहं वदामि। निस्पृहो नाचरेद्यस्तु नियोगं पद्मसंभव अंधकूपे निपतति स च आशु नरके ध्रुवम्। कश्चित् उद्योगी केनचित् नियुक्तः, सर्वकारेण नियुक्तः कश्चित् उद्योगी भवति। सः उद्योगी सः निस्पृहः, नाम स्वार्थम् अविचिन्त्य, नाम यतोहि तस्य प्रतिमासं धनं लभ्यते, तस्मै वेतनं लभ्यते, वेतनप्राप्तिः भवति इति कृत्वा सः कर्मणि अत्यन्तं निष्ठुरः स्यात्। परन्तु अधुना मम स्थितिः का अस्ति? वेतनं तु दीयते, मम यज्ञयागादिषु भागः उपलभ्यते, परन्तु मम कार्यमेव न चलति। कोऽपि दण्ड्यः नरकं न प्रविशति। अतः यः निस्पृहः नाचरेत् नियोगं, नाम स्वीयं कार्यं यः न करोति सः अंधकूपे पतति। अंधकूपे, जलरहिते अंधकूपे पतति आशु झटिति इति। अपि च नियोगी न नियोगं यः करोति कमलासन प्रभोः वित्तं समश्नाति स भवेत् काष्ठकीटकः। यः कश्चित् नियोगी नाम उद्योगी केनचित् नियुक्तः यजमानेन दत्तं धनं प्रतिमासं स्वीकरोति, परन्तु तस्य कार्यं न करोति चेत् तस्य वेतनेन यत्सर्वं सुखम् अनुभूतं तत् पापसाधनं भवति। तेन पापेन सह किं भवति इत्युक्ते काष्ठे कीटः जायते। काष्ठे
कीटः जायते सः। अपि च योष्णाति लोभाद् वित्तानि प्रजाभ्यः वा महीपतेः नियोगी नरकं याति यावत् कल्पशतत्रयम्। अपि च केचन किं कुर्वन्ति, न केवलं वेतनम् अलं न भवति, अतः किं कुर्वन्ति, उत्कोचं स्वीकुर्वन्ति। उत्कोचः इत्युक्ते किं वदन्ति, लञ्चं, तर्हि ब्रैब् स्वीकरणं। तर्हि उत्कोचम् अपि बहवः स्वीकुर्वन्ति, ये प्रजाभ्यः महीपतेः लोभात् वित्तानि स्वीकुर्वन्ति। प्रजाभ्यः, लोके विद्यमानजनेभ्यः ये उत्कोचं स्वीकुर्वन्ति, तेषां किं फलम् इत्युक्ते कल्पशतत्रयम्। कल्पशतत्रयं ते नरके निपतन्ति, तेषाम् उद्धारः एव नास्ति। आत्मकार्यपरो यस्तु स्वामिनं च विलुम्पति भवेद्वेश्मनि मंदात्मा आखुः कल्पशतत्रयम्। यः स्व अधीने विद्यमानाः सेवकाः भवन्ति खलु, इदानीं कश्चित् अधिकारी भवति, तस्य अधीने अनेके जनाः कार्यं कुर्वन्ति, सेवकाः, प्यून्, अटेण्डर् इत्यादि जनाः। एतैः कार्यालयकार्यं सम्पादयेत् तत्तु युक्तं, परन्तु कार्यालयकार्यम् असम्पाद्य स्वकीयगृहकार्यं सम्पादयति चेत् सः आखुः, मूषकः भवति, सः कल्पशतत्रयम् इति। अधुना बहवः तादृशाः उपलभ्यन्ते, तेषां कृते इदं मार्गदर्शनं भवति। यमस्य वचनं नियोगी यस्तु वै भूत्वा आत्मवेश्मनि भोक्षति भृत्यान्मयि कर्म करणे राज्ञो मार्जारतां व्रजेत्। एवं प्रतिमासं वेतनं स्वीकृत्य यः कर्म अकृत्वा स्वीयपदे विराजते, तादृशः सर्वथा मार्जारः भूत्वा बहूनि वर्षाणि यावत् दुःखम् अनुभवति। अतः हे ब्रह्मन्, मम इदानीं कार्यं नास्ति, एकं तु मम वेतनं मास्तु, इतः परं मम वेतनमेव मास्तु, अहं कार्यं त्यक्त्वा गच्छामि, अथवा मम कार्यं किमपि देहि इति सेवकः भूत्वा यमः तस्मिन् सन्दर्भे चतुर्मुखं पृच्छति। एतादृश संवादरूपाः कथाः बह्व्यः अत्र उपलभ्यन्ते। तत्र तत्र अस्माकं सुभाषितवचनानि उपलभ्यन्ते, अस्माकं जीवनमार्गदर्शक वचनानि अत्र उपलभ्यन्ते इति पुराणसंहिताम् अतः अत्यन्तं कान्तासंहिततया इति वदन्ति। तद्वत् पुराणसंहिता भवति। नारदीयपुराणस्य विषये वक्तुम् एतावत्पर्यन्तं मह्यम् अवकाशं कल्पितवद्भ्यः निदेशकेभ्यः तथा निदेशकचरेभ्यः, अन्ये ये अत्र नियोजकाः सन्ति, कार्यसंयोजकाः सन्ति, तेभ्यः सर्वेभ्यः अहं धन्यवादान् वितनोमि। नमस्कारः। वयं पवित्रिताः अद्य भवतां मुखारविन्दात् नारदपुराणस्य वैशिष्ट्यं श्रुत्वा तत्र भवतां व्याख्यानं शृण्वन् काव्यप्रकाशे अतद्गुणालङ्कारः इति कश्चन अलङ्कारः वर्तते, भवद्भिः श्रुतं स्यात्, दृष्टं स्यात्। तत्र कश्चन प्रसिद्धः श्लोकः वर्तते, गाङ्गमं बुसितमं भुजामुनं उभयत्र मज्जतः इति। राजहंस तव सैव शुभ्रता चीयते न चापचीयते इति। तथा
भवतां राजहंससदृशानां भवतां वचांसि श्रुत्वा किमर्थमिच्छेत् साक्षात् भवन्तः श्री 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 विश्वेश्वरतीर्थशरणानां समुपासकाः वर्तन्ते, शिष्याः वर्तन्ते। तादृशानां पवित्रजनानां भवतां वचनानि श्रुत्वा अद्य वयं पवित्रताः। कदाचित् यथा भवद्भिः उक्तं मम मनसि आसीत्, अरे सर्वे गच्छन्ति जनाः प्रयाग कुम्भमेलां प्रति इति चिन्तयन् आसम्, किन्तु इदानीं भवतां वचांसि श्रुत्वा किं वदामः, रिलीव्ड् इति वदामः किल इंग्लिश् भाषायां तथा मनसि चिन्ता आसीत्, अरे सर्वे गच्छन्ति अहं तु वयं गन्तुं न पारयामः इति चिन्ता कश्चन विचारः आसीत्। किन्तु प्रकृष्टं यागानां स्थानां प्रयागस्य महत्त्वं भवतां वचोभिः श्रुत्वा अत्यन्तम् आनन्दम् अनुभूतं। वयं सर्वेपि पवित्रिताः। वयं जानीमः नारदपुराणं भवद्भिः आदौ एव उक्तं 25,000 श्लोकात्मकं बृहत् पुराणमिति। तादृशं बृहत्तमं पुराणम् उद्दिश्य एकहोरावधौ परिचयः कार्यः इत्युक्ते महते क्लेशाय भवति। किन्तु नारदपुराणे ये विशेषांशाः वर्तन्ते तान् सर्वान् अपि भवन्तः अस्माकं पुरस्तात् उपस्थापिताः। भवद्भिः महान् प्रमोदः। एवमेव पुनः अग्रेपि भवतां व्याख्यानं श्रोतुं वयम् इच्छामः। महान् प्रमोदः। धन्यवादः। संतोष ఎవరైనా बहु पूर्वं पुराणम् इदं पठितमासीत्। अधुना पुनः भवतां प्रेरणया पुनः एकवारं तस्य अवलोकनं ज्ञातम्। अस्माकं सौभाग्यं वयमपि नारदपुराणस्य संक्षिप्तपरिचयः श्रुतः अस्माभिरपि। अनेके अंशाः भवद्भिः अत्र उक्ताः, लिखितमस्ति अत्र। संतोष सर एकेपि यं कमपि विषयं ज्ञातुमिच्छन्ति, प्रष्टुमिच्छन्ति चेत् पृच्छन्तु कृपया। केवलं रुक्माङ्गदस्य कथाम् एव एकदिवसात्मकमपि पर्याप्तं न भवति वक्तुं। न भवति। अपि च एतस्य पुराणस्य आरम्भे गङ्गायाः प्रयागस्य च माहात्म्यं विद्यते, पुनः मध्ये पुनः विद्यते, अन्ते पुनः मोहिन्याः पापपरिहारार्थं तत्र सर्वतीर्थानाम् अटनं भवति। तत्र पुनः प्रयागस्य माहात्म्यं वर्णितमस्ति। अतः उपक्रमे, उपसंहारे, मध्ये च पुनः आवर्तनेन विशिष्टविषयकथनेन इदं पुराणं प्रयागपुराणम् अथवा गङ्गापुराणमित्यपि वक्तुं शक्यते। उत्तमम्। यस् मङ्गलादीनि मङ्गलमध्यानि मङ्गलान्तानि। सो नारदपुराणं तथा नारदपुराणस्य महत्त्वं तथा वर्तते। अद्य महान् दिवसः अस्ति अस्माकं कृते। ओके संतोष। केऽपि न सन्ति। सर एतावत्पर्यन्तं वयं नारदपुराणपरिचयस्य व्याख्यानं श्रुतवन्तः। इदानीं नीलकण्ठमहोदयेन उक्तरीत्या व्याख्यानस्य विशेषान् सर्वानपि नीलकण्ठमहोदयेनैव उक्ताः विषयाः सर्वेपि। तथापि तत्र अत्यन्त अनुरागेण इतः पूर्वमपि वेदव्याख्यानमालायाम् एतेषां व्याख्यानमासीत्। पुनः पौनःपुन्येन अस्माकम् आह्वानम् अङ्गीकृत्य अत्यन्त वात्सल्येन नाम यथा वयं पृष्टवन्तः तथा समनन्तरमेव ते अङ्गीकृतवन्तः। एवं विषयः इतः पूर्वं भागवतपुराणम् उद्दिश्य व्याख्यानं कृतवन्तः किल? वेदविषये भवतां काले द्वैतवेदान्तम् अधिकृत्य तत्र वेदान्तं कृतवन्तः। तत्र 25,000 नारदपुराणम् अधिकृत्य अनेके विषयाः तैः अत्यन्त विशदतया तत्र उपस्थापितवन्तः। तेभ्यः संस्कृतपरिषत् पक्षतः, सभापक्षतः,
मत्पक्षतश्च हृदयपूर्वकं धन्यवादाञ्जलिं समर्पयामि। एवमेव अस्माकम् अद्यतनसभायाः अध्यक्षेभ्यः आचार्यनीलकण्ठमहोदयेभ्यः अपि धन्यवादान् समर्पयामि। एवम् अत्र उपस्थितेभ्यः सर्वेभ्यः ज्येष्ठेभ्यः संस्कृतविद्वद्भ्यः अनुरागिभ्यः सर्वेभ्यः अपि धन्यवादान् वितरामि। एवं श्वः अपि तत्र 11:00 तत्र संतोष जोशी वर्यस्य व्याख्यानं वर्तते मत्स्यपुराणम् उद्दिश्य प्रयागमार्गम् अधिकृत्य अत्रापि मत्स्यपुराणे अपि अध्याये षट्कम् इति मन्ये सर् तदपि तया वर्णनं विद्यते। वायुपुराणे, मत्स्यपुराणे, पद्मपुराणे, नारदपुराणे सर्वत्रापि प्रयागस्य माहात्म्यं भवति। नारदपुराणे श्रवणेन मत्स्यपुराणस्य एवं नारदपुराणस्य तत्र समानांशाः विद्यन्ते। सम्बन्धः पुराण अनुक्रमणिकविषयेपि तत्र अनयोः द्वयोः एव गणना क्रियते इति तत्र पुराणसङ्ख्याविषये, श्लोकसङ्ख्याविषये इत्यादि विषयेषु। यतः 11:00 व्याख्यानं भविष्यति, अतः भवन्ति सर्वेपि सकाले समागत्य सभां सफलां कुर्वन्तु इति सर्वान् प्रार्थये। शान्तिमन्त्रेण सभा। भरद्वाजः वर्तते? सर् अस्ति। भरद्वाज मुखं दर्शयतु। गुरुचरणानाम् आशीर्वादं प्राप्नोतु बेटा। ओके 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 अस्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ओम तत्सत्। नमस्ते, धन्यवादाः। जय सीताराम, जय सीताराम, जय सीताराम। नमस्कारं सर, नमस्कारं। नमस्कारं। Thank you. नारायण